अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टपञ्चाशः सर्गः। ततस्तस्य गिरिशृङ्गे महेन्द्रस्य महाबलाः हनूमत्प्रमुखा प्रीतिं हरयो जग्मुरुत्तमम् तं ततः प्रीतिसंहृष्टा प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तम् अपृच्छ दनिलात्मजम्। कथं दृष्ट्वा त्वया देवी कथं वा तत्र वर्तते तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः त्वत्वतः सर्वमेतन्न प्रब्रूहि त्वं महाकपे श्रुत्वा तच्चिन्तयिष्यामो भूयः कार्यविनिश्चयम् यच्चार्दस्तत्र व्यक्तव्यो गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः स नियुक्तस्ततस्तेन सम्पृष्टः तनूरुहाः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवता महेन्द्राग्रात् कामाप्लुतः उदद्धेर्दक्षिणं पारं काङ्क्षमाणः समाहितः गच्छ तच्च हि मे घोरं विघ्नरूपमिवाभवत् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं पन्तानमावृत्य मेने विघ्नं च तं नगम् उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमम् कृता मे मनसा बुद्धिर्भेत्तव्योऽयं मयेति च प्रहतं च मया तस्यालाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रधा व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः पुत्रेति मधुरां वाणीं मनःप्रह्लादयन्निव पितृव्यं चापि मां विद्धि सकायं मातरिस्वनः मैनाकमिति विख्यातं निवसन्तं महोददौ पक्षवन्तः पुरा पुत्रा बभूवुः पर्वतोत्तमाः चन्दत पृथिवीं चेरुर्बाधमानः समन्ततः श्रुत्वा नगानां चरितं महेन्द्रपाकशासनः चिच्चेद भगवान् पक्षान् वज्रेणैषां सहस्रशः अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे रामस्य च मया साह्ये वर्तितव्यमरिन्दमा रामो धर्मभृतां श्रेष्ठो माहेन्द्रसमविक्रमः एतत् श्रुत्वा वचस्तस्या मैनाकस्य महात्मनः कार्यमावेद्य तु गिरिर्वुद्यतं च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यान्तर्हितः शैलो मानुषेण उपश्मता शरीरेण महाशैलशैलेन च महोददौ उत्तमं जवमास्ताय शेषं पन्तानमास्थितः ततोऽहं सुचिरं कालं वेगनाभ्यगम्पति ततः पश्याम्यहं देवीं सुरसां नागमातरम् समुद्रमध्ये स देवी वचनं मामभाषत मम भक्षप्रदिष्टस्त्वम् अमरैर्हरिसत्तमा अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयम् रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीता हृता भार्या रावणेन दुरात्मना तस्या सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य
साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणानुरूपं च व्याधितं तु मुखं तया तद्दृष्ट्वा व्याधितं चास्यं ह्रस्वं व्यहकरमं वपुः तस्मिन् मुहूर्ते च पुनः बभूवाङ्गुष्टमात्रकः अभिपत्यासु तद्वक्त्रं निर्गोतोऽहं ततः क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः आत्तसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानरा ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छायामे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मे पहृता गतिः ततो मे बुद्धिरुत्पन्ना किं नाम गगने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिः शोचता पातिता मया तदोद्राक्षमहं भीमां राक्षसीं सलिलेशयाम् प्रहस्य च महानादं उक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तम् इदं वाक्यमशोभनम् क्वासि घन्ता महाकाय क्षुदिताय ममेप्सितः भक्षप्रीणय मे देहं चिरमाहारवर्जितं भाडमित्येव तां वाणीं प्रत्यगृह्णामहं ततः आस्य प्रमाणादधिकं तस्या कायमपूरयम् तस्याश्चास्यं महाद्भीमं वर्धते मम भक्षणे न च मां साधु बुबुदे मम वा निकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलम् सा विसृष्टभुजा भीमा पपातलवणाम्भसी मया पर्वतशङ्काशा निकृत्तहृदया सती शृणोमि कगतानं च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता आं हत्वा पुनरेवाहं कृत्यमात्ययिकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदतेर्लङ्का यत्र च सा पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरम् प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशत्ताच्चापि कल्पान्तगणसन्निभा अट्टहासं विमुच्यन्ति नारी काप्युत्थिता पुरः जिगांसन्तीं ततस्तां तु ज्वलदग्निशिरोरुहम् सव्यमुष्टिप्रहारेण पराजित्य सुभैरवाम् प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरनिर्जिता विक्रमेण ते यस्मात् तस्माद् विजेतासि सर्वरक्षां सशेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणन्तः पुरगतं न चापश्यं सुमुद्यमाम् ततः सीतामवस्यन्तु रावणस्य निवेशने शोकसागरमासाद्य न पारमुपलक्ष्ये
सोचता च मया दृष्टं प्रकारेण समावृतम् काञ्चनेन विकृष्टेन गृहोपवनमुत्तमम् सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये सिंसुपापादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् आधूरे सिंसुपावृक्षात् पश्यामि वरवर्णिनीम् श्यामं कमलपत्राक्षिम् उपवासकृशाननम् तदेकवासः संवितां रजोद्वस्तशिरोरुहाम् शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थिताम् राक्षसीभिर्वरूपाभिर्क्रूराभिरविसंवृताम् मांसशोणीतभक्ष्याभिर्व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्जमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृर्चिन्ता परायणा भूमिशय्याभिवर्णाङ्गी पद्मिनिवा हिमागमे रावणाद्विनिवृत्तार्धा मर्तव्यकृतनिश्चया कदं चिन्ममृगासा भाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव सिंसुपावृक्षे पश्यन्नहमवस्थितः ततो हलहालाशब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु सिंसुपावृक्षे पक्षीव गहने स्थितः ततो रावणधाराश्च रावणश्च महाबलः तं देशं समनुप्राप्ता यत्र सीता भवत्स्थिता तद्दृष्ट्वा तवरारोहा सीता रक्षो महाबलम् सङ्कुच्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानं तपस्विनीं तमुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्चीरा प्रपतितः बहुमन्यस्व मामिति यदि चेत्त्वं तु दर्पान्मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पश्यामि रुधिरं तव एतच्छ्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमम् राक्षसाधम रामस्य भार्या ममित तेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कदं न पतिता तव किञ्चिद्वीर्यं तव नार्ययो मां भर्तुरसन्निधौ अपहृत्यागतः पापतेना दृष्टो महात्मना न त्वं रामस्य सदृशो दास्येत्यस्य न युजस्यसे यज्ञीयः सत्यवादी च रणश्लाघी च राघवः जानक्या परुषं वाक्यं एवमुक्तो दशाननः जज्ज्वला सहसा कोपाच्चितास्ता इव पावकः विवर्त्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणम् मैथिलीं हन्तुमारब्धस्त्रीभिर्हाहाकृतं तथा स्त्रीणां मध्यातः समुत्पत्य तस्य भार्या दुरात्मनः वरामण्डोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्धितः सीतया तव किं कार्यं महेन्द्र समविक्रमा मया सह रमास्वाद्या मद्विशिष्टा न जानकी देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रामस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्या सहसा नीतो भवनं स्वं निशाचरः
याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भक्तः सयामासार्वाक्यैर्क्रूरैः सुधारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तथा तासां सीतां प्राप्य निरर्धकम् वृथा गर्जितनिश्चेष्टा राक्षस्य पिशितासनाः रावणाय ससंसुप्ता सीताद्यवसितं महत् ततस्ताः सहिताः सर्वा विहितास निरुध्यमा परिक्षिप्य समन्तातां निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं धीना प्रशुशोच सुदुःखिता तासां मध्या समुत्थाय त्रिजटा वाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्माय साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसां च विनाशाय भर्तुरस्याजयाय च अलमस्मात् परित्रातुं राघवाद् राक्षसीगणम् अभियाचाम वैदेहीं एतद्धि मम रोचते यस्या ह्येवं विदस्वस्म दुःखिताय प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमम् प्रणिप्रात प्रसन्ना हि मैथिली जनकात्मजा ततः सा ह्रीमति बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तद्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीतया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकुकुणां हि वंशस्तु ततो मम परस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वं केन कथं चेह प्राप्तो वानरपुङ्गवा का च रामेण ते प्रीतिस्तन्मे सिंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्याहमप्यब्रवं वचः देवि रामस्य भर्तुस्ते सहायो भीमविक्रमाः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतम् भर्त्राहं प्रेषितस्तभ्यं रामेण क्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथि स्वयम् अङ्गुलीयमभिज्ञानम् आदत्तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवी किं करणवाण्यहम् रामलक्ष्मणयो पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयति प्रणम्य शिरसा देवीम् अहमार्यामनिन्दिताम् राघवस्य मनोह्लादम् अभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यता मयमुत्तमः मणिर्येण महाबाहु रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमद्भुतम् प्रायच्छत् परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्रामम् इहाभ्युद्गतमानसः उत्तरं पुनरेवेदं निश्चित्य मनसा तया हनुमान् मम वृत्तान्तं वक्तुमर्हसि राघवे यदा श्रुत्वैव न चिरात्तावुभौ रामलक्ष्मणौ सुग्रीवसहिता वीरौ उपेयातां तदा कुरु
यज्जन्यदा भवेते तद्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्सौ म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरम् ततो वर्धतमेकायस्तदा पर्वतसन्निभः युद्धकाङ्क्षिं वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्णं तु भ्रान्तप्रस्त्रमृगद्विजम् प्रतिबुद्धा निरीक्ष्यन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समाभ्यागतः क्षिप्रं रावणाय चक्षिरे राजवन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबला दुर्बुद्धेस्तस्य राजेन्द्र तव प्रियकारिणः विदमाज्ञापाय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषमशीतिसाहस्रं शूलमुद्गुरपाणिनां मया तस्मिन् वनोद्देशे परिगेण निषूदितं तेषां तु हतशेषार्येते गत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाय चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमक्रमम् तत्रस्तान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्काया स वै विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालीनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिगेणातिघोरेण सूदयामि सहानुगम् तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिगेणैव तान् सर्वान् नयामि यमसादनम् मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सह सैन्यानान् वै सर्वानेवाभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलम् बहुवीराक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरी पुत्रं कुमारं रणपण्डितं सहसाकं समुत्क्रान्तं पादयोच्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयम् तमक्षमागतं भग्नं निशम्य स दशाननाः तत इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेशसु संक्रुद्धो बलिनं युद्धदुर्मदम् तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवम् नष्टौजसं रणे कृत्वा परं हर्षमुपागमम् महतापि महाबाहु प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविषह्यं हि मां बुद्ध्वा स्वबलं चावमर्दितम् ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्यतिवेगितः ऋजुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टच्च लङ्कागमनं राक्षसानं च तं वदम् तत्सर्वं च मया तत्र सीताद्धमिति जल्पितम् अस्याहं दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरस
पुत्रर्वानरो हनुमानहम् रामदूतं च मां विद्धि सुग्रीव सचिवं कपिम् सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः सुग्रीवच्च महातेजः सत्त्वां कुशलमब्रवीत् धर्मार्धकामसहितं हितं पद्यमुवाच च वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साह्यायमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वदं प्रति तत्र सहाय्य हेतिर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण महाप्रभुः चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्षणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराज कृतः सपुप्लवातं प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनात्विह तेन प्रस्तापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमाणीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरर्विदमन्ति बलं तव वानराणां प्रभावो हि नेकेन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्वाम् अहेत्य विहितो मया मामैक्षतस्ततः क्रुद्धश्चक्षुषा प्रदहन्निव तेन वद्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूला त्यज्यतामेष निश्चयः राजशास्त्रव्यपेते हि मार्गः संसेव्यते त्वया दूतवद्या हि राजशास्त्रेषु राक्षसा दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहच्च पराधेऽपि दूतस्यातुलविक्रमा विरूपकर्णं दृष्टं नवोदस्तीति शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं क्षणवल्कैश्च जीर्णैः कार्पसजैः पटैः राक्षसा सिद्धसन्नाहस्ततस्ते चण्डविक्रमाः तदा दह्यन्त मे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैः यन्त्रितस्य च राक्षसैः ततस्ते राक्षसाः शूरार्बद्धं मामाग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागता ततोऽहं सुमहाद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बद्धं प्रकृतिस्तत्थितः पुनः आयसं परिगं गृह्यातानि राक्षांससूदयम् ततस्तन्नगरद्वारां वेगनाप्लुतवानहम् पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुराम् दश्याम्यहमसम्भ्रातो युगान्ताग्निरिव प्रजाः विनिष्टा जानकी व्यक्तं न ह्यदग्ध प्रदृश्यते लङ्कायां कच्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य हि महत्कार्यं मयेदं विततिकृतम् इति शोकसमाविष्टश्चिन्तमाहमुपागतः अताहं वाचमस्रोषं चरणानां शुभाक्षरां
जानकी न च दग्धेति विस्मयोदन्तभाषितम् ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतं गिरम् अदग्धा जानकीत्येवं निमितैश्चोपलक्षिता दीप्यमाने तु लाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वातः सुरभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं पृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टच्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मदर्शनकाङ्क्षया ततः पवनचन्द्रार्का सिद्धगन्धर्वसेवितम् पन्तानमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यदा वदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 58 सर्गः।